हरिः ॐ श्रीगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः। अथ प्रस्तावपद्धतिः प्रथमा। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः। सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः। भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपज्ञमशेषतः पृथिव्यां प्रथितो राघवः पादुकाप्रभावः। वर्णस्तोमैर्वगुलसुमनो वासनाम् उद्वहन्तीम् आम्नायानां प्रकृतिमपरां संहितां दृष्टवन्तं। पादे नित्यप्रणिहितधियं पादुके रङ्गभर्तुः त्वन्नामानं मुनिमिह भजे त्वामहं स्तोतुकामः। दिव्यस्थानात् त्वमिव जगतीं पादुके गाहमाना पादन्यासं प्रथममनघा भारती यत्र चक्रे योगक्षेमं सकलजगतां त्वय्यधीनं स जानन्। वाचं दिव्यां दिशतु वसुधा श्रोत्रजन्मा मुनिर्मे नीचेऽपि हन्त मम मूर्धनि निर्विशेषं तुङ्गेऽपि यन्निविशते निगमोत्तमाङ्गे प्राचेतसः प्रभृतिभिः प्रथमोपगीतं। स्तोष्यामि रङ्गपदि पादुकयोर्युगं तत् धत्ते मुकुन्दमणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समतां ममोक्तिः। गङ्गाप्रवाहपतितस्य कियानि वस्यात् रत्योदकस्य यमुना सलिलाद्विशेषः। विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपतिविभ्रमपादुके त्वां व्यङ्क्तुं क्षमा सदसति विगदाप्यसूयाः। सन्तस्पृशन्तु सदयैर्हृदयैः स्तुतिं ते अश्रद्धदानमपि नन्वधुना स्वकीये। स्तोत्रे नियोजयसि मां मणिपादुके त्वं देवप्रमाणमिह रङ्गपतेस्तथात्वे तस्यैव देवि पदपङ्कजयोर्यथा त्वं। यदाधारं विश्वं गतिरपि च यस्तस्य परमा तमप्येकाधत्से दिशसि च गतिं तस्य रुचिरां। कथं सा कंसारेर्दुहिनहरदुर्बोधमहिमा कवीनां शूद्राणां त्वमसि मणिपादस्तुतिपदम्। श्रुतप्रज्ञासम्पन्महितमहिमानः कति कति स्तुवन्ति त्वां शन्तश्रुतिकुहरकण्डूहरगिरः। अहं त्वल्पस्तद्वद्यदिह बहु जल्पामि तदपि त्वदायत्तं रङ्गक्षितिरमणपादावणिविदुः। यदेशस्तौमि त्वां त्रियुगचरणत्रायिणि ततो महिम्नः का हानिस्तव मम तु सम्पन्निरवधिः। शुनालीढा कामं भवतु सुरसिन्धुर्भगवती तदेषा किं भूता स तु सपति सन्तापरहितः।
मितप्रेक्षालाभक्षणपरिणमत्पञ्चशपदा मधुक्तिस्त्वय्येषा महितकविसंरम्भविषये न कस्येयं हास्या हरिचरणधात्रीक्षितितले मुहुर्वात्याधूते मुखपवनविस्फूर्जितमिव निस्सन्देहनिजापकर्षविषयोत्कर्षोऽपि हर्षोदय प्रत्योडक्रमभक्तिवैभवभवद्वैयात्यवाचालितः रङ्गाधीशपदत्रवर्णनकृतारम्भैर्निकुम्भैर्गिरां नर्मास्वादिषु वेङ्कटेश्वरकविर्नासीरमासीदति रङ्गक्ष्मापतिरत्नपादु भवतीं तुष्टुशतो मे जवात् जृम्भन्तां भवतीयसिञ्चितसुधा सन्दोहसन्देहदाः श्लाघाघूर्णितचन्द्रशेखरजटाजङ्गालगङ्गापयः त्रासादेशविशृङ्खलप्रसरनोत्सिक्ता स्वयं सूक्तयः हिमवन्नलसेतुमध्यभाजां भरताप्यर्चितपादुकावतंसः अतबोधनधर्मतः कवीनाम् अखिलेष्वस्मि मनोरथेष्वबाह्यः अनिदं प्रथमस्य शब्दराशेः अपदं रङ्गधुरीनपादुके त्वां गतभीतिरभिष्टुवन्विमोहात् परिहासेन विनोदयामि नाथम् वृत्तिभिर्बहुविधाभिराश्रिता वेङ्कटेश्वरकवेः सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीं निषेवताम् अपारकरुणाम्बुदेस्तव खलु प्रसादादहं विधातुमपि शक्नुयां शतसहस्रिकां संहितां तथापि हरिपादुके तव गुणौघलेशस्थितेः उदाहृतिरियं भवेदिति मितापि युक्ता स्तुतिः अनुकृतनिजनादां सूक्तिमापादयन्ती मनसि वचसि च त्वं सावधाना मम स्याः विषमयति यथासौ निद्रया दूरमुक्तः परिषदि सह लक्ष्म्या पादुके रङ्गनाथः त्वयि विहिता स्तुतिरेषा पदरक्षिणी भवति रङ्गनाथः पदे तदुपरि कृता सपर्या नमतामिव नाकिनां शिरसि त्वयि विहिता स्तुतिरेषा पदरक्षिणी भवति रङ्गनाथः पदे तदुपरि कृता सपर्या नमतामिव नागिनां शिरसि इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रस्तावपद्धतिः प्रथमा। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय नमः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।